ओम श्री परमात्मने नमः। अथ विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्त भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। वैशंपायनवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर्वाच किमेकं दैवतं लोके किं वाप्येकं परायणं। स्तुवन्तः कं कमर्चन्तः प्राप्नुर्युर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तोर्जन्म संसार बन्धनात्। भीष्मवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं। स्तुवन्नाम सहस्रेण पुरुषः सत्तोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन्मनसा यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं। लोकनाथ महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं। पवित्राणां पवित्रं यो मंगलानां च मंगलं। दैवतं देवतानां च भूतानां यो वयः पिता। यथा सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेवायुगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः। ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वखट्कारो भूतभव्यभवत्प्रभुः। भूतकृत् भूतभृतभावो भूतात्मा भूतभावनः। पूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगवितां नेता प्रधाना पुरुषेश्वरः। नारसिंही वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूतादिनिधिरव्ययः। शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमा। अप्रमेयो ऋषिकेशो अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्तविष्टः स्थविरो ध्रुवः। आग्रह्यो शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशान प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशा शरणं शर्म विश्वरीता प्रजा भवः। अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अज सर्वेश्वर सिद्धि सिद्धिः सर्वादिरच्युता। वृखा कपीरमेयात्मा सर्वयोगा विनिसृतः। वसुर्वसुमनः सत्यः सम्मात्मा सम्मितः समः। अमोघा पुण्डरीकाक्षो वृखकर्मा वृखाकृतिः। रुद्रो बहुशिर
ज्योतिरावभ्रुर्विश्वयोनि शुचिस्रवाः अमृत शाश्वत स्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानो विश्वक्सेनो जनार्दनः वेदो वेदविदङ्गव्यो वेदांगो वेदवित्कपिः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहस् चतुर्दष्टा चतुर्भुजः भ्राजिर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशो रमोघः शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् नमेयात्मा महातधृक महेश्वासो महीभरता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सूतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विश्वात्मा सुरारिः गुरु गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषास्रगवी वाचस्पतिरुदारधिः आग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात आवर्तनो निवृत्तात्मा संवृत संप्रमर्दनः अह संवर्तको वह्नि रनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सत्कृता साधुर् जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा सृष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृखाहि वृखवो विष्णुर्वृखपरवा वृकोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिपिविष्टा प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरो मन्त्रस् चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवोद्भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदप्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितानन्तजिता इष्टो विशिष्टाशिष्टेन शिखण्डी नहुषो वृखः क्रोधा क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रार्थितः प्राणः प्राणदो वासवानुजम् अपां निधिरधिष्ठात्मन् म प्रमत्ता प्रतिष्ठितः स्कन्धः स्कन्धधरो धूर्यो वरदो वायुवाहना वासुदेवो बृहद्भानो रादिदेवा पुरन्दरः वृक अशोकस्तारणस्तारः सूरः सौरजनेश्वरः अनुकूला शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत महार्तिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः
महीधरो महाभागो वेगवान् मिताशनाः उद्भवाक्षो वनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहाः व्यवसायो व्यवस्थानः स्थानः स्थानदो ध्रुवाः परर्धि परमस्तुष्टा तुष्टः पुष्टः शुभेक्षणः रामो वीरामो विरजो मार्गो नेयो नयो नयाः वीरा शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठ पुरुषा प्राणः प्राणदः प्रणवापृथोः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजाः ऋतुसुदर्शन कालः परमेष्ठी परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणाः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्टो भूधर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमा क्षामः समीहनः यज्ञ इज्जो महेज्यश्च क्रतुशत्र सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रता सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृद मनोहरो जितक्रोधो वीरबाहु विदारणः स्वापना स्वावशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुप धर्मकृद्धर्मी सतसक्षरमक्षरामा अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणाः गवस्तनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृतभोक्ता कपीन्द्रो भूरिदक्षिणाः सोमपो मृत्मपा सोमः पुरोजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशार्हं सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मुदित विक्रमः अम्भो निधिरन्तात्मा महोदधिशयोऽन्तकः अजो महाधा स्वभाव्यो जितां मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मं त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गम्भीरो गहनो गुप्तश्चक्र गदाधरः वेदाः स्वाङ्गोचितः कृष्णो दृढसङ्कर्षणोच्युता वरुणो वारुणो वृक्षः पुष्पदाक्षो महामनाः भगवान् भगः नंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर दारुणो द्रविणप्रदाः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजाः त्रिशामा शामगः सामा निर्वाणं भेषजं भिषाका सन्न्यास कृक्षमा शान्तो निष्ठा शान्तिपरायणः शुभांगा शांतिदा स्रष्टा कुमुदा कुवलेशया गोहितो गोपतिर्गोप्ता बृखभाक्षो बृखप्रियाः अनिर्वर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृक्षिवाः श्रीवत्सवक्ष श्रीवासः श्रीपति श्रीमतां वराः श्रीदः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनाः श्रीधरा श्रीकर श्रेयः श्रीमाङ्गल्योकत्रयाश्रयः स्वच्छः स्वाङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयाः उदीर्ण सर्वतश्चक्षुरनीशः शाश्वतस्थिराः भूषयो भूषणो भूतिर्विशोकशोकनाशनाः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनाः अनिरुद्धो प्रतिरथः प्रद्युम्नो मीतविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेवः कामपालः कामी काम
कृतांगमाः अनिर्देश्य वपुर श्रीमान अनिर्देश्य विष्णुवीरो ननन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मा विवर्धनाः ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्रह्मण प्रियाः महाक्रमो महाकर्मा महातेजा महोरगाः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्य स्तव प्रिय स्तोत्रम स्तुति स्तोतारण प्रिया पूर्ण पूरयिता पुण्य पुण्यकीर्तिरणमया मनोजवस्तीर्थ करो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणाः सूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनाः भूतावासो वासुदेवः सर्वासु निलयो नलाः दर्पः दर्पदो दृप्तो दुर्धरथ पराजिता विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किं यत् तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्ण वर्णो हेमांगो वरांगश्चंदनांगदी वीरः विषमः शून्यो घ्रीताश्चीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधराः तेजो बृकोद्युतिधराः सर्वशस्त्रभृतांवराः प्रग्रहो निग्रहो व्याघ्रो नैकशृंगो गदाग्रजाः चतुर्मूर्तिश्चतुर्बाहुस् चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकशारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुंदर सुंदो रत्नाभा सुलोचनाः अर्को वाजासन श्रृंगी जयन्तः सर्वविजयी सुवर्ण बिंदुराक्षोभ्य सर्ववागीश्वरेश्वराः महाहृदो महागरतो महाभूतो महानिधिः कुमुदा कुंदर कुंदः पर्जन्यः पवनो नीलाः अमृताशोमृतवपुः सर्वज्ञ सर्वतो मुखाः शूलवा सुब्रता सिद्धि शत्रुजित शत्रुतापनाः न्यग्रो धोदुम्बरश्च सस्वत चारु चांद्र निषूदनाः सहस्रार्ची सप्तजिह्वा सप्तैधाः सप्तवाहनाः अमूर्तिरनघ्यो चिन्त्यो भयकृत भयनाशनाः अनुबृहत् कृशः स्थूलो गुणभिन्नर्गुणो महान् अधृत स्वधृत स्वांस्यः प्राग्वंशो वंशवर्धनाः भारकृत कथितो योगी योगीशः सर्वकामदाः आश्रम श्रवण क्षामः सुपर्णो वायुवाहनाः धनुर्धरो धनुर्वेदो दंडो दम इता दमः अपराजिता सर्वसहो नियंता नियमो यमः सात्वान् सात्विकः सत्यः सत्य धर्म परायणः अभिप्रायः प्रियार्होरहः प्रिय प्रीतिवर्धनः विहाय सद्गतिर्ज्योतिः सुरुचिर्हूत विभोः रविर्विलोचन सूर्यः सविता रविलोचनाः अनंतो हुत भुग भोक्ता सुखदो नैकजोग्रजाः अनिर्विन्यासदामर्षि लोकाधिष्ठान मद्भुताः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुग स्वस्ति दक्षिणाः और रौद्रा कुंडली चक्री विक्रम्योर्जित शासनाः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणाक्षमिणां वराः विद्वत्तमो वीतभयः पुण्यश्रवण कीर्तनाः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनाः विरहारक्षण शान्तो जीवन पर्यवस्थिताः
अनंता रूपोऽनंता श्रीजृजित्युमन्युभयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जन्मादिर्भीर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्रणदः प्रणवापनः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युर्जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभृद यज्ञकृत यज्ञी यज्ञभुग यज्ञसाधनः यज्ञान्तकृत यद्गुह्य मनमन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नंदन स्रष्टा चितीशः पापनाशनः शंखभृन्नन्दकी चक्रीर शार्गधन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुधाः ओम सर्वप्रहरणायुधा ओम नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्या नामशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सोमुत्रेह च मानवा वेदान्तगो ब्रह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्योद्धान समृद्धः स्यात् क्षुद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म मर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यमुत्तमम् न भयं क्वाचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान बलरूपा गुणान्विता रोगातो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदा दुर्गान्यातीरतत्याशु पुरुषः पुरुषोत्तमः स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनः न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इतीदं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्यो युज्येतात्म सुख क्षान्ति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रा नक्षत्राखं दिशो भूमहो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्व स योगक्षय राक्षसाम जगद्वंशे वर्तते दाम कृष्णस्य चराचराम इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनाचारः प्रथमं परिकल्प्यते आचार प्रभवो धर्मो धर्मस्य प्रवृच्युत ऋषय पीतरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवाम योगो ज्ञान यथा संख्यं विद्या शिल्पादिकर्म च वेदा शास्त्राणि विज्ञान मेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतः
भूतं पृथक् भूतान्यनेकशः स्त्रीलोकान्न व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्वयः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेति य इच्छेत पुरुषः श्रेयं प्राप्तुं सुखानि च विश्वेशरमजं देवं जगतः प्रभवाप्ययाम भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् इति श्री विष्णु सहस्रनाम स्तोत्रम् श्री श्री कृष्णार्पणमस्तु।